सर्वतोर्यनिनादी च सर्वातोऽध्यपरिग्रहः सर्वतुर्यनिनादी च सर्वातोऽद्यपरिग्रहः सर्वतुर्यनिनादी च सर्वातोऽद्यपरिग्रहः व्यालरूपो गुहावासी गुहो मालीतरङ्गवित् व्यालरूपो गुहावासी गुहामालीतरङ्गवित् व्यालरूपो गुहावासी गुहा गुहो मालीतरङ्गवित् त्रिदशस्त्रिकालधृक्कर्म सर्वबन्धविमोचनः त्रिदशस्त्रिकालधृक्कर्म सर्वबन्धविमोचनः त्रिदशस्त्रिकालधृक्कर्म सर्वबन्धविमोचनः बन्धनस्त्वसुरेन्द्राणां युधिशत्रुविनाशनः बन्धनस्त्वसुरेन्द्राणां युधि शत्रुविनाशनः बन्धनस्त्वसुरेन्द्राणां युधि शत्रुविनाशनः साङ्ख्यप्रसादो दुर्वासाः सर्वसाधुनिषेवितः साङ्ख्यप्रसादो दुर्वासाः सर्वसाधुनिषेवितः साङ्ख्यप्रसादो दुर्वासाः सर्वसाधुनिषेवितः प्रस्कन्दनो विभागज्ञो अतुल्यो यज्ञभागवित् प्रस्कन्दनो विभागज्ञो अतुल्यो यज्ञभागवित् प्रस्कन्दनो विभागज्ञो अतुल्यो यज्ञभागवित् सर्ववासः सर्वचारी दुर्वासा वासवो मरः सर्ववासः सर्वचारी दुर्वासा वासवो मरः सर्ववासः सर्वचारी दुर्वासा वासवो मरः हैमो हेमकरो यज्ञः सर्वधारीधरोत्तमः ऐमो हेमकरो यज्ञः सर्वधारीधरोत्तमः हैमो हेमकरो यज्ञः सर्वधारीधरोत्तमः लोहिताक्षो महाक्षश्च विजयाक्षो विशारदः लोहिताक्षो महाक्षश्च विजयाक्षो विशारदः लोहिताक्षो महाक्षश्च विजयाक्षो विशारदः सङ्ग्रहो निग्रहः कर्ता सर्पचीरनिवासनः संग्रहो निग्रहः कर्ता सर्पचीरनिवासनः संग्रहो निग्रहः कर्ता सर्पचीरनिवासः निवासनः मुख्यो मुख्यश्च देहश्च काहलिः सर्वकामदः मुख्यो मुख्यश्च देहश्च काहलिः सर्वकामदः मुख्यो मुख्यश्च देहश्च काहलिः सर्वकामदः सर्वकालप्रसादश्च सुबलो बलरूपधृत् सर्वकालप्रसादश्च सुबलो बलरूपधृत् सर्वकालप्रसादश्च सुबलो बलरूपधृत् सर्वकामवरश्चैव सर्वदः सर्वतोमुखः सर्वकामवरश्चैव सर्वदः सर्वतोमुखः सर्वकामवरश्चैव सर्वदः सर्वतोमुखः आकाशनिर्विरूपश्च
निपातीह्यवसः खगः। आकाशनिर्विरूपश्च निपाति ह्यवसः खगः आकाशनिर्विरूपश्च निपाति ह्यवसः खगः रौद्ररूपोऽंसुरादित्यो बहुरश्मिः सुवर्चसी। रौद्ररूपोऽंसुरादित्यो बहुरश्मिः सुवर्चसी रौद्ररूपोऽंसुरादित्यो बहुरश्मिः सुवर्चसी वसुवेगो महावेगो मनोवेगो निशाचरः। वसुवेगो महावेगो मनोवेगो निशाचरः वसुवेगो महावेगो मनोवेगो निशाचरः सर्ववासी श्रियावासी उपदेशकरो करः। सर्ववासी श्रियावासी उपदेशकरो करः सर्ववासी श्रियावासी उपदेशकरो करः मुनिरात्मनिरालोकः सम्भग्नश्च सहस्रदः। मुनिरात्मनिरालोकः सम्भग्नश्च सहस्रदः मुनिरात्मनिरालोकः सम्भग्नश्च सहस्रदः पक्षी च पक्षरूपश्च अतिदीप्तो विशाम्पतिः। पक्षी च पक्षरूपश्च अतिदीप्तो विशाम्पतिः पक्षी च पक्षरूपश्च अतिदीप्तो विशाम्पतिः उन्मादो मदनः कामो ह्यस्वत्थोऽर्थकरो यशः। उन्मादो मदनः कामो यस्वस्थोऽर्थकरो यशः उन्मादो मदनः कामो यस्वस्थोऽर्थकरो यशः